నమస్తే అండి హనుమంతుడికి మూడు ప్రదక్షిణలు కానీ ఐదు ప్రదక్షిణలు కానీ లేదా పదకొండు ప్రదక్షిణలు కానీ చేస్తే చాలా మంచిది హనుమంత్ ప్రదక్షిణ చేసేటప్పుడు ఇలా ఈ మంత్రం చెప్పుకుంటూ ప్రదక్షిణ చేయాలి మంత్రం ఆంజనేయం మహావీరం ब्रह्मविष्णु सिवात्मकं तरुणार्कप्रभं शान्तं रामदूतं नमाम्यहम् आञ्जनेयं महावीरं ब्रह्मविष्णु सिवात्मकं तरुणार्कप्रभं शान्तम् रामधूतं नमाम्यहम् आञ्जनेयं महावीरं ब्रह्मविष्णुशिवात्मकं तरुणार्कप्रभं शान्तं रामधूतं नमाम्यहम् आञ्जनेयं महावीरम् ब्रह्मविष्णु सिवात्मकं तरुणार्कप्रभं शान्तं रामदूतं नमाम्यहम् आञ्जनेयं महावीरं ब्रह्मविष्णु सिवात्मकं तरुणार्कप्रभं शान्तम् रामदूतं नमाम्यहम् आञ्जनेयं महावीरं ब्रह्मविष्णुशिवात्मकं तरुणार्कप्रभं शान्तं रामदूतं नमाम्यहम् आञ्जनेयं महावीरम् ब्रह्मविष्णु शिवात्मकं तरुणार्कप्रभं शान्तं रामधूतं नमाम्यहम् आञ्जनेयं महावीरं ब्रह्मविष्णु शिवात्मकं तरुणार्कप्रभं शान्तं रामदूतं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूदमुख्यं श्रीरामदूतं शिरसा नमामि श्रीराम राम रामेति रमे रामे मनोरमे सहस्रणामतत्तुल्यम् रामनामभरानने ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् थेङ्क्स् फर् वाचिङ्ग् बसु व्लाग्स्